ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। संजय उवाच तं त्वथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमेशमुपस्थितम् अनायजुष्टमस्वर्गम् अकीर्तिकरमर्जुन। क्लैब्यं माश्गमः पार्था नैतत्तयुपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्त्वा परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिप्रतियत्स्यामि पूजार्हा परिसूदन। गुरून् हत्या हि महानुभावान् श्रेया भोक्तुं भैक्षमपीह लोके। हर्तार्थकामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्ध्वान्। न चैतद्विद्मा कतरन्यगरीय यद्वा जयेम यदीव न जयेयुः। यानेव हत्वा न जीविषाम तेव स्थितः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यश्रेयसन्निश्चितं ब्रूहि तन्मे शिष्यस्त्वेऽहं साधिमां त्वां प्रपन्नम्। न हि प्रपश्यामि ममानुपद्यात् यत्शोकमुच्चश्रणमिन्द्रियाणाम्। अवाप्यो भूमावसपत्नमृध्यं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न यत्स्या इति गोविन्द्यम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः। श्रीभगवानुवाच असत्त्वान् अन्वसच्वस्तं प्रज्ञावादांश्च भाषसे। गतसूनागतासंश्च नानुशोचन्ति पण्डितः। न त्वेवाहं जातु नाशं न त्वं नेमे जनाधिपः। न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मार्ता स्पर्शास्तु कन्त्वेया शीतोष्णा सुखदुःखदाः। आगमापायिनो नीत्वा तं तितिक्षस्व भारत। यं हि न व्यथयन्त्वेते पुरुषं पुरुषर्षभ। समदुःखसुखं धीरं समृतत्वाय कल्पते।
अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यसक्त्वा शरीरिणः अनाशिनः प्रमेयस्व तस्माद्युध्यस्य भारत। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं यैनम् अजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वाशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्यम् अदाच्योऽयम् अक्लेद्यो शश्व एव च नित्यः सर्वगतः स्नानुर् अचलोऽयं सनातनः। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवा मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्त्यनिधनन्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवत् चैनमन्यः शृणोति श्रुत्याप्येनं वेद न चैव कश्चित्। देहि नित्यम् अबद्धोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न तं शोचितुमर्हसि। सधर्ममपि चावेक्ष्व न विकम्पितुमर्हसि। धर्माधियुद्धसेयोन्नत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं सर्गदारम् अपवृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः सधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते वयं संभावितस्व चाकीर्तिं मरणादतिरिच्यते। अवाच्यवादंश्च बहुं
वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखोत्तरं नु किम् हतो वा प्राप्स्यसि स्वर्ग्यं जित्वा वा भक्ष्यसे महीम् तस्मादुत्थिष्ठ कौन्तेय युद्धाय कृतनिश्चयाः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततः युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता सांख्ये बुद्धियोगे तीमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्त्यश्च बुद्धायो व्यवसायिनं यमिमं पुष्पितं वाचं प्रपद्यन्त्या विपश्चिताः वेदो वादरतः पार्था नान्यदस्ति वादिनः कामात्म्यानाः सर्गपरा जन्मकर्म फलप्रदं क्रियाविशेषबहुलं भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्त्यानां तया पाहतचेतसं व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्या विषया वेदा निस्त्वैगुण्या भवर्जुन निर्द्वन्द्वो नित्यसत्यस्थो निर्योगक्षम आत्मवान् यावनर्थ उदपाने सर्वतः संप्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानताः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गस्तकर्मणि योगस्था कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्ध्यो समभूत्या समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगधनञ्जय बुद्धौ शरणमन्विष्य कृपणः फलहेतवः बुद्धियुक्ता जहतीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धाभिनिर्मुक्त्वा पदं गच्छन्त्वनामयम् यदा ते मोहकलीलं बुद्धिर्व्यतितरिष्यति तदा गन्त्यासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्याते यदा स्थास्यति निश्चला समाधवचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्त केशव स्थितधीर् किं प्रभाषेत
किमशीता व्रजेत किम्। श्रीभगवान् उवाच प्रजहाति यदा कामन् सर्वान् पार्थो मनोगतान् आत्मन्येवात्मना तुष्ट्वा स्थितप्रज्ञस्तदुच्यते। दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितो धीर्मुनिरुच्यते। या सर्वत्रानभिस्नेहः तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते स्वयं कुर्मङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसोवर्जं रसोपस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति वशभं मनः। तानि सर्वाणि संयम्य युक्ता आशितमत्पराः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायता विषयान् पुंसाः सङ्गस्तेषुपजायते संगत् संजयते कामः क्रामत् क्रोधो विजायते। क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषाभियुक्तस्तु विषयानिन्द्रियश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरसोपजायते। प्रसन्नो चेतसो ह्यासु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तस्य कुतः सुखम् न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतं जन्मनानुविधीयते तदस्वाहरतिं प्रज्ञं वायुर्नामिव अंभसि। तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी। यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमानमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामं यः सर्वं पुंश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। येषा ब्रह्मस्थितिः पार्थ
नैनं प्राप्य विमुह्यति स्थित्वा समन्त्वकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।